नमो नमः। सम्भाषणमिदं मम छात्रेण सिद्धान्तेन सह कृतमस्ति। अहम् अगस्त्यगुरुकुलम् इति एकस्यां संस्थायां संस्कृताचार्यारूपेण कार्यं कुर्वती अस्मि। सिद्धान्तः अपि अगस्त्यगुरुकुले पठति। तत्र सः मम छात्रः। अहम् इदानीं नेदर्लेण्ड्स् देशे वसामि मम पत्या सह। सिद्धान्तः लण्डन् नगरे वसति। सः प्रवासार्थं नेदर्लेण्ड्स् देशं तस्य परिवारेण सह आगतवान् आसीत्। तत्समये सः मम गृहम् अपि आगतवान्। किञ्चित् कालं सः अनन्तरं तस्य परिवारसदस्याः सर्वे मम गृहे यापितवन्तः। सः बहु उत्सुकः आसीत् मया सह संस्कृतसम्भाषणस्य एकं चित्रं करणीयमिति। अनन्तरं वयं सर्वे चिन्तयन्तः आस्म चित्रं कर्तुं किं सम्भाषणं कुर्मः इति। तत्समये तस्य माता लता महोदया उक्तवती, इदं सन्दर्भम् इदानीन्तनसन्दर्भमेव स्वीकृत्य सम्भाषणं कुरुताम् इति। अनन्तरं तस्य पिता, सिद्धान्तस्य पिता हरिसुतन् महोदयः एव सम्पूर्णस्य चित्रस्य मुद्रणं मोबैल् मध्ये कृतवान्। सर्वे सम्भाषणं पश्यन्तु, आनन्दम् अनुभवन्तु, संस्कृतं शिक्षन्तां च। हरि ओम् आचार्य। हरि ओम् सिद्धान्त। बहु सन्तोषः भवान् मम गृहम् आगतवान् इति। अहमपि बहु सन्तुष्टः अस्मि। आगच्छतु, अन्तः आगच्छतु। धन्यवादः। सिद्धान्त, कथम् इंग्लैण्ड् देशात् नेदर्लेण्ड्स् देशम् आगतवान्? अहं फेरी मध्ये आगतवान्, अपि कार्यानेन आगतवान्। सिद्धान्त, भवान् कैः सह आगतवान्? अहं मम पित्रा, मात्रा, अनुजेन सह आगतवान्। सिद्धान्त, नेदर्लेण्ड्स् देशे भवान् किं किं दृष्टवान्? नेदर्लेण्ड्स् देशे अहं चीज़् फैक्टरी दृष्टवान्, काष्ठपादरक्षं दृष्टवान्, काष्ठपादरक्षं कथं कुर्वन्ति इति दृष्टवान्। अहं बहु पुरातन विण्ड्मिल् दृष्टवान्। ओ अद्भुतं। सिद्धान्त, किञ्चित् क्षीरं पिबति वा? अहं गोक्षीरं न पिबामि, मह्यम् अलर्जि अस्ति इति मन्ये बीजक्षीरं पिबामि। अस्तु, अहं किञ्चित् बीजक्षीरम् आनयामि। अस्तु। स्वीकरोतु सिद्धान्त। धन्यवादः आचार्य। पिबतु। श्वः नेदर्लेण्ड्स् देशे किं किं पश्यति? श्वः अहम् आम्स्टर्डाम् नगरं पश्यामि, अपि कतिचन डैक्स् पश्यामि। ओ उत्तमं। सिद्धान्त, बहु प्रयाणं कृतवान् अस्ति, बहु बुभुक्षा अस्ति इति मन्ये। किञ्चित् भोजनं खादतु। अस्तु। आगच्छतु। उपविशतु। अस्तु। स्वीकरोतु। अस्तु। बहु सुगन्धः बहु सम्यक् अस्ति। ओ खादतु। बहु रुचिकरम् अस्ति। ओ बहु सन्तोषः। खादतु, सम्यक् खादतु। So I am editing this video and I thought of adding another video clip. This clip was not a part of our script, but at the end, before leaving, Siddhant's parents wanted him to do namaskaram, do the prostrations to his teacher. Though I don't like to get it done, his parents wanted him to do. It's a nice way to preserve our culture and tradition. And before doing the prostrations, Siddhant did the Abhivadaye, which is the traditional way of introducing oneself before prostrating. This is done to teachers, to elders, to anybody who is revered.
So it's basically an introduction where the person says his gotra, his pravara, to which lineage he belongs, which sutra he follows, and finally his name. I will make a separate video on the Abhivadaya alone, what it means. But for now, you can see the Abhivadaya that Siddhant did. अभिवादये भार्गव श्रावण आप्लवान औरव जामदग्नायः पञ्जारिषेयः प्रवरान्मृतः श्रीवत्सगोत्रम् आवस्तम्भसूत्रयजुशाखा अध्याये श्रीवेङ्कटकृष्णशर्मा नाम अहमस्मि भूः शुभं भूयात् विद्यावान् भव भवती लण्डन् नगरम् आगच्छतु मम गृहे वसतु अस्तु निश्चयेन आगच्छामि अस्तु पुनर्मिलामः राम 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 राम